श्रीऋणहरिगणेशस्तोत्रम्। सृष्टयादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः। सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम्। एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं। सहस्रावृतकना सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुत संख्याभिः पुरसचरणमीरितं। लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। सृष्टयादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः। सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम्। एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं। सहस्रावृतकना सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुत संख्याभिः पुरसचरणमीरितं। लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। सृष्टयादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत् फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं सहस्राव्रतकना सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरसचरणमीरितं लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत् फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं सहस्राव्रतकना सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरसचरणमीरितं लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः
गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत् फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं सहस्रावृतकना सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुत संख्याभिः पुरसचरणमीरितं लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत् फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं सहस्रावृतकना सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुत संख्याभिः पुरसचरणमीरितं लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं सहस्रावृतकना सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुत संख्याभिः पुरसचरणमीरितं लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मृतिमात्रतः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं सहस्रावृतकना सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुत संख्याभिः पुरसचरणमीरितं लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मृतिमात्रतः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं सहस्राव्रतकना सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरसचरणमीरितं लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टयादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं सहस्राव्रतकना सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरसचरणमीरितं लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टयादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः गणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरसचरणमीरितं सहस्राव्रतकना सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुत संख्याभिः पुरसचरणमीरितं लक्ष्यमावृतना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मृतिमात्रतः। इति श्री गणपति स्तोत्रम् श्री गणेशार्पणमस्तु। ओम गं गणपतये नमः।